तं भस्मसा चकाराम्बिका तदा अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः ततोऽधुतसटकोपात् कृत्वा नादं सुभैरवं पपादासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चाधरेणान्यान् जघान समहासुरान् केषाञ्चित् पाटयामास नखैर्गोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसकृतास्तेन तथा परे पपौचरुधिरं कोष्ठादन्येषान् धृतकेसरः क्षणेन तद्बलं सर्वं क्षयन्नेतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं चक्षयितं कृत्स्नं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् स्वस्ति श्रीमार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये श्रीजगदम्बार्पणमस्तु जय दुर्गे जय दुर्गे जय दुर्गे। अथ सप्तमोऽध्यायः ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः ददृशुस्ते ततो देवीं विशद्भासां व्यवस्थितां सिंहस्योपरि शय्येन्द्रशृङ्गे महति लाञ्छने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्ये तत्समीपगाः ततः कोपं चकारोच्चैरम्बिकातानरीं प्रति कोपेन चास्या वदनं वशीवर्णमभूत्तदा भ्रुकुटिला तस्या ललाटफलकाद्धृतं कालीकरालवदनादिश्रान्ता साशिनी विचित्रखट्वाङ्गधरा नरमालाविभूषणा वीपिचर्मपरिधाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वा ललनभीषणा निमग्ना रक्तनयना नादा पूरितदिग्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् पाष्णिग्राहाङ्कुशग्राहयोधघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधन् तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैः शर्वयज्ञति भैरवम् एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य कैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राहर्षा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममता भक्षय चान्यानन्यां शाताडयत तदा असिनायकाः केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डोऽभिरुद्रावतां कालीमतिभीषणां शरवशैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामास चक्रैश्चण्डः क्षिप्तैर्सहस्रशः तानि चक्राण्येकानि समानान्तरमुखम् बभुर्यथार्कबिम्बानि सुबहूनि घनोदरम् ततो जहासातिरुषा भीमं भैरवनादिनी कालीकरालवदना दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चास्य
केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽभ्यधावतान् दृष्ट्वा चण्डन्निपातितम् तमप्यपातयद्भूमौ सा खड्गाभिहतं वृषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डन्निपातितम् मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाः समिश्रमभ्येत्य चण्डिकाम् मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिर्वाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्मात् चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि। स्वस्ति श्री मार्कण्डेय पुराणे सूर्यसावरणिके मन्वन्तरे देवी माहात्म्ये सप्तमः श्री जगदम्बार्पणमस्तु। जय दुर्गे जय दुर्गे जय दुर्गे। अथ अष्टमोऽध्यायः। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च निपातिते बहुलेषु सैन्येषु क्षैधेष्वसुरेश्वरः ततः कोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामान्येषः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बोनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कालकालदौर्हृदा मौर्याः कालिकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं जास्वनैः पूरयामास धरणी जगनान्तरम् ततः सिंहो महानादमतीव कृतवान् घण्टास्वनेन तन्नादानम्बिका चोपब्रह्मयत् धनुर्जा सिंहघण्टानां नादा पूरितविमुखा निनादैर्भीषणैः काले दिग्गे विस्तारितानां तन्निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सर्वशैः परिवारिताः एतस्मिन्नन्तरे भूपविनाशाय सुरगर्जा भवायामदसिंहानामतिवीर्यबलान्विताः ब्रह्मेश विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्णं यद्रोपैश्चण्डिकाययोः यस्य देवस्य यद्रोपै यथा भूषणवाहनम् तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययो हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलो आयाता ब्रह्मणः शक्तिर्ब्रह्माण्डेत्यभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरधराहना योद्धुमभ्याययो दैत्यानन्दिका गुहरूपिणी तथैव वैष्णवे शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा शार्ङ्गखड्गहस्ताभ्युपाययो यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययो तत्र वाराहिं बिभ्रतीतनुम् नारसिंहेन सिंहस्य बिभ्रते सदृशं वपुः प्राप्ता तत्र सदाक्षेपक्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभीषाणो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरात्मविनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतन्नादिनी सा चाह धूम्रजटिलमीशानमपराजिता भूतत्वं गच्छ भगवन् पावकं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावतिदर्वितो येषां ये दानवास्तत्र युद्धाय समुपस्थिताः
त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयातपातालं यदि जीवितुमिच्छत बलावले पादथ चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत दुर्भ्यन्तमच्छिवापिदेवः यतो नियुक्तो लौक्येन तया देव्या शिवः स्वयं शिवज्योतिः लोकेऽस्मिन् ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातं महासुराः अमर्षापूरिता जग्मुरित्र कात्यायनी स्थितां ततः प्रथममेवाग्रे शरशक्तिवृष्टिभिः ववर्षुरुद्धतामनिशास्तां देवीमरालयः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वथान् चिच्छेदलीलयात्मात धनुर्मुक्तैर्महेश्वभिः तस्याग्रतस्तथा काले शूलपातविदारितान् खट्वाङ्गपोथितांश्चारिणीं कुर्वते व्यसरक्तदां कमण्डलजलाक्षेपहतवीर्यान् हतौजसः ब्रह्माणी चाकरोच्छत्रोन् येन स्मधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवीं दैत्यान् दधान कौमारी तथा शक्त्यातिकोपनाम् ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्यां रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षरवक्षसः वाराहमूर्त्यान्यपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यां भक्षयन्ते महासुरान् नारसिंही च चाराजो नादा पूर्णदिगम्बरा चण्डाट्टहासैरसुरा शिवज्योत्यभिभूषिताः पेतुः पृथिव्यां पतितां सांशखादाक्षसा तदा इति मात्रगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपाये विविधैर्नेषु देवान् सैनिकाः पलायनपलान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणो महासुरः युधे सकला पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रे स्वमध्येन रक्तबीजमताडयत् कुलशेनारस्याशोऽसुरावशोषम् समुत्तस्थस्ततो योधास्तद्रोपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जाताः सर्वेऽव्यबलविक्रमाः ते चापि युधोस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रं शस्त्रपातात् भीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा बवारक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चाभिगदया दैत्यः सर्वा देवाहनत् पृथक् माविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेना सञ्छतशोऽसुराः तैश्चासुरास्रक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत्ततो देवा भयमाजग्मुरुत्तमम् तान् निषण्णान् सुरान् दृष्ट्वा चण्डिका प्राहसत्वरम् उवाच काले चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दोन्महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ती च रणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्तया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानकम् मुखेन काले जगृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथ गदया तत्र चण्डिका
हतस्य देहातो बहुसुस्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीक्षति मुखे समुद्रकालेस्य रक्तपातान् महासुराः तांश्च खादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिर्विष्णुभिः जघानरक्तबीजन्तम् चामुण्डापीतशोणितम् स्वपपातमहे पृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमकुलमवापुस्पृशा तेषां मातृगणो जातो नरकास्रङ्मदोद्धतः स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये अष्टमः श्रीजगदम्बार्पणमस्तु जय दुर्गे जय दुर्गे जय दुर्गे। अथ नवमोऽध्यायः। ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्मणि शुम्भश्चातिकोपनः ऋषिरुवाच चकार कोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हते स्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन् निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटा क्रुद्धा हन्तुं देवीमुपाययोः आजगाम महावीर्यः शुम्भो विश्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धन्तु मातृभिः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमदेवोग्रं मेघयोरिव वर्षतोः चिच्छेदास्तां चरास्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास साङ्गेषु शस्त्रौघैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्म चादाय सुप्रभम् अताडयन् मूर्तिसिंहं देव्या वाहनमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशु चिच्छेद चर्म चाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् कोपाद्मातो निशुम्भोदशूलं जग्राह दानवः आयान्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्यासकतां सोऽपि चिक्षेपचण्डिकां प्रति सापि देव्यास्त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशु हस्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् सरतस्तराजुच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नवः तमायान्तं थमालोक्य देवी शङ्खमवादयत् ज्या शब्दं चापि धनुषश्चकारातीव दुस्सहं पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना ततः सिंहो महानादैश्चादिदेव महामदैः पूरयामास गगनं तथैव दिशो दश ततः काली समुत्पद्य गगनं स्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनासे तिरोहिताः अट्टाट्टहासं शिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परञ्जयो दुरात्मं तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिरन् देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ते वह्निकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तलोकत्रयान्तरं निर्घातनिस्वनो घोरोचितवानरनीपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहितान् छरान् चिच्छेदस्वशुरैरुग्रैः शतशोथसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतम् सरराभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः
आजघान शरैर्देवी कालीं केसरिणं तथा पुनश्च कृत्वा बाहूनामयुतं धनुजेश्वरः चक्रायुतेन दिदिरश्छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेद देवी चक्राणि स्वशरैः सायकां शतां ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुं दैत्यसैन्यसमावृतः तस्यापतत एवाशु गदां चिच्छेद चण्डिका खड्गेन शितधारेण गजशूलं समादरे शूलहस्तं समायान्तं निशुम्भमरार्दनं हृदि विव्याजशूलेन वेगाभिद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयानि विस्मृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवर्ततः शिरश्चिच्छेद खड्गेन ततो सावपतद्भुवि ततः सिंहश्चकादोग्रदंष्ट्राक्षुण्णशिरोधरान् असुरांस्तां तथा काली शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्नाः केचिन्नेषुर्महासुराः ब्रह्माणि मन्त्रपूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराही तुण्डघातेन केचित् चूर्णीकृता भुवि खण्डखण्डनं च चक्रेण वैष्णव्या दानवाकृताः वज्रेण चैन्द्रीहस्ताग्रविमुक्तेन तथा परे केचित् विनेशुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूते मृगाधिपैः स्वस्ति श्रीमार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये नमः श्रीजगदम्बार्पणमस्तु जय दुर्गे जय दुर्गे जय दुर्गे अथ नवमोऽध्यायः दशमोऽध्यायः ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावलेपदुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे चातिमानिनी देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैता दुष्टमय्येव विषम्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुरेकैवासीत् तदाम्बिका देव्युवाच अहं विभूत्या बहुभिर्यरूपैर्यदा स्थिता तत्समृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिरुवाच ततः प्रवृते युद्धं देव्या शुम्भस्य शोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणम् शरवर्षैः श्रितैः शस्त्रैस्तथा चास्त्रैः सुदारुणैः तयोर्युद्धमभूद्भूय सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शशोमुजेयान्यथाम्बिका भवञ्चतानि दैत्येन्द्रस्तप्रतीघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरि भवञ्चलीयैर्हुङ्कारोच्चारणादिभिः ततः शरचतैर्देवीमाच्छादयतसोऽसुरः सापि न कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्नेदनुषिदैत्येन्द्रस्तथा शक्तिमथादये चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रजवानुमत अभ्यधावतां देवी दैत्यानामधिवेश्वरा तस्यापतत एवासु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैः सुतैर्बाणैः चर्मचार्ककराबलम् अश्वां चापयामास रथं सारथिना सह हताश्वसदा दैत्यश्च
छिन्नधन्वा विसारते जग्राहमुग्रं घोरमम्बिकानिरोध्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैश्वरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहारामयितले सदैत्यराजः सहसा पुनरे तथोत्थितः उत्पत्य चक्रगृह्योच्चै देवीं गगनमास्थितः तत्रापि सा निराधारायुधेन चण्डिका दैत्यश्चण्डिका च परस्परं चक्रतौ प्रथमं सिद्धमुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिकासः उत्पाट्य भ्रामयामाच चिक्षेपधरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगवान् अभ्यधावत दुष्टात्मा चण्डिकानिधनेच्छया तमायान्ततो देवी सर्वदैत्यजनेश्वरम् जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सकतासुपपातोऽभ्यां देवी शूलाग्रवीक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां समर्पतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवापनिर्मलं चापवन्नवः उत्पातमेघाः सोल्काये प्रागाः संस्तेषमय्ययोः सरितो मार्गवाहिन्यस्तथा संस्तत्र भारते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वाललितं जगोः अवालयं स्तथैवान्येन ऋतुश्चाप्सरो गणाः बहु पुण्यास्तथा माता सुप्रभो भूद्विवाकरः स्वस्य श्रीमार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये दशमः श्रीजगदम्बार्पणमस्तु जय दुर्गे जय दुर्गे जय दुर्गे। अथ एकादशोऽध्यायः। ॐ ऋषिरुवाच देव्याः ते तत्र महासुरेन्द्रे सेन्द्रासुरावह्नि पुरोगमास्ताम् कात्यायनीं तुष्टपुरिष्टलाभात् विकाशिवक्त्राब्ज विकासिताशाः देवे प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवि चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैकदाप्यायते कृत्स्नमलङ्घ्यवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बरे तत्काले स्तुतिस्तव्य परापरोक्तिः सर्वभूताय देवि भुक्तिमुक्तिप्रदायिनी त्वं स्तुता स्तुतयेका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणि नमोऽस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनार्त शरणागतदीनार्थ परित्राणपरायणे परित्राणपरायणे सर्वस्यार्तिहरे देवी सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते
नमोऽस्तु ते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणे कौशाम्भक्षरिके देवि नारायणि नमोऽस्तु ते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तु ते मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारी रूप संस्थाने नारायणि नमोऽस्तु ते शङ्खचक्रगदाशार्ङ्गगृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तु ते गृहीतोऽग्रमहाचक्रे दंश्रोद्धृतवसुन्धरे वराहरूपिणि शिवे नारायणि नमोऽस्तु ते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तु ते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रि नारायणि नमोऽस्तु ते शिवदूते स्वरूपेण हत दैत्यमहाबले घोररूपे महारामे नारायणि नमोऽस्तु ते संश्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तु ते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रि महामाये नारायणि नमोऽस्तु ते मेघे सरस्वति वरे भूतिभाभ्रमितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तु ते दुर्गे देवी नमोऽस्तु ते एतत्ते वदनं सौम्यल्लोचनत्रयभूषितम् मातु नः सर्वभूतेभ्यः कात्यायनि नमोऽस्तु ते ज्वालाकरालमत्युग्रमशेषासुरसूदनम् त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तु ते हिनस्ति दैत्यतेजांसि स्वनेनापूर्यया जगत् सा घण्टा पातु नो देवि पापेभ्यो नः सुतानिव असुरासृग्वसा पङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वान्नता वयम् रोगानशेषान् रोगानशेषान् अपहंसि तुष्टाः अपहंसि तुष्टाः उष्टातु कामान् उष्टातु कामान् सकलानभीष्टान् सकलानभीष्टान् त्वामाश्रितानां त्वामाश्रितानां न विपन्नराणां न विपन्नराणां त्वामाश्रिता हि त्वामाश्रिता हि आश्रयतां प्रयान्ति आश्रयतां प्रयान्ति एतत्कृतं यत्कदनन्वयाद्यधर्मद्विषां देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च कात्तदन्या ममत्वकर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम् रक्षांसि यत्रोग्रविशाश्चनादा यत्रारयोदस्यु बलानि यत्र दावानलो यत्र दधाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरि त्वं परिपासि विश्वम् विश्वम् विश्वेशवन्द्या भवति भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्रा देवि प्रसीद परिपालय नो निभीते नित्यं यथा सुरवधावधुनैव सद्यः पापानि सर्वजगतां प्रशमन्मयासोत्पातपाकजनितां समहोपसर्गान् प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणे त्रैलोक्यवासिनामेभ्ये लोकानां वरदा भव देव्योवाच वरदाहं सुरगणा वरह्यं मनसेच्छत तं ऋणध्वं प्रयच्छामि जगतामुपकारकम्
देवा ऊचुः सर्वाबाधाप्रशमनम् सर्वाबाधाप्रशमनम् त्रैलोक्यस्याखिलेश्वरी त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम् अस्मद्वैरिविनाशनम् देव्युवाच वैवस्वतेन्दरे प्राप्ते अष्टाविंशतिने युगे शुम्भो निशुम्भश्चैवान्या उत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तां सदा नवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तागन्ता भविष्यन्ति दाढिनीमसुगोपमाः ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्यामनावृष्ट्यामनम्भसे मुनिभिः संस्कृता भूमौ सम्भविष्याम्ययोनिजा ततश्चतेन नेत्राणां निरीक्षिष्याम्यहं मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीमतिमां ततः ततोऽहमखिलोकमात्मदेहसमुद्भवैः हरिष्यामि सुराशाकैरावृष्टैः प्राणधारकैः शाकं हरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरम् दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानन्दमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं रामरं रूपं कृत्वा सङ्ख्येन षट्पदं त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरं भ्रामरीति मान् लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यसंशयम् स्वस्ति श्रीमार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये नारायणी स्तुतिरेकादशः श्रीजगदम्बार्पणमस्तु जय दुर्गे जय दुर्गे जय दुर्गे द्वादशोऽध्यायः ॐ देव्युवाच एभिस्तवैश्च मां नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां शमयिष्याम्य संशयम् मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वधं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम् शत्रुभ्यो न भयं तस्य दस्युतो वा न राजतः न शस्त्रो न गतो योगात् कदाचित् सम्भविष्यति तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं महत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पादं माहात्म्यं शमये नमः यत्रैतत्पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम् बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममैतन्माहात्म्यमुच्चार्यं श्राव्यमेव च जानता जानता वापि बलिभोजां यथा कृतां प्रतीक्षिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिके तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्विता सर्वाबाधानिर्मुक्तो धनधान्यसमन्वितः
मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा तन्माहात्म्यं तथा चोत्पत्तयत्वा पराक्रमं च युद्धेषु निर्भयः पुमान् रिपवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वता शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासुमाहात्म्यं शृणुयान् मम उपसर्गाश्च मय्यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च गृभिर्दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे जनानां मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेव नाशनं सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृदुच्चरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितयन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्तु शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारः दस्युभिर्वावृतशून्ये गृहीतो वापि शत्रुभिः सिंहाव्याघ्रो यातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धकतोऽपि वा आघूर्णितो वा वातेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे वृषदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतां सर्वदेवानां तथैवान्तरधीयत त्यापि देवानिरातङ्का स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसके तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः एवं भगवती देवी सानित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् त्वयैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं दुष्टारुद्धिं प्रयच्छति व्याप्तं तयैतत् सकलं ब्रह्माण्डं मनुजेश्वर महादेव्या महाकाली महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातने भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते सुता सम्पूजिता पुष्पैर्गन्धधूपादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभाम् स्वस्ति श्री मार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे देव्याश्चरितमाहात्म्ये द्वादशः श्रीजगदम्बार्पणमस्तु जय दुर्गे जय दुर्गे जय दुर्गे अथ त्रयोदशोऽध्यायः ॐ ऋषिरुवाच एतत्ते कथितं भूपदेवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ये दन्धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे
तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैवर्णां भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः सनराधिपः प्रणिपत्य महाभागं तमृषिं संशितव्रतं निर्विण्णोतिममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदीपुरिणमास्थितः स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्या कृत्वा मूर्तिं महीमयीम् अर्हणां चक्रतुस्तस्याः पुष्पधूपाग्निदर्पणैः निराहारौ यदात्मानौ तन्मनस्कौ समाहितौ ददतुस्तो बलिं चैव निजगात्राश्रुभुक्षितम् एवं संसाराधयतोऽस्त्रिभिर्वर्षैर्यदात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देव्युवाच यत्प्रार्थ्यते त्वया भूपत्वया च कुलनन्दना मत्सस्तत्प्राप्यतां सर्वं परितुष्टा ददामि ते मार्कण्डेय उवाच ततो भव्ये नृपो राज्यमविभ्रंशन्यजन्मने अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं भव्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकम् देव्युवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपोनः स्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्म देवाग्निवस्वतः सावर्णिको मनुर्नाम भवान् भुवि भविष्यति वैश्यवर्यत्वया यश्च वरोऽस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिध्ये तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिरचितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियऋषभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियऋषभः सूर्याजन्म समासाद्य सावर्णिर्भविता मनुः क्लीं ॐ स्वस्ति श्री मार्कण्डेय पुराणे सूर्य सावर्णिके मन्वन्तरे देवी माहात्म्ये त्रयोदशः श्री जगदम्बार्पणमस्तु जय दुर्गे जय दुर्गे जय दुर्गे अथ उत्तरन्यासः अथ चक्रन्यासः ओम शम्भुतेजोज्ज्वलज्वालामालिनिपावके ह्रां नन्दायै हृदयाय नमः ओम शम्भुतेजोज्ज्वलज्वालामालिनिपावके ह्रीं रक्तदन्तकाय शिरसे स्वाहा ओम शम्भुतेजोज्ज्वलज्वालामालिनिपावके ह्रूं शाकम्भरीशिकाय विषटे ओम शम्भुतेजोज्ज्वलज्वालामालिनिपावके ह्रैं दुर्गायै कवचाय हुं ओम शम्भुतेजोज्ज्वलज्वालामालिनिपावके ह्रौं भीमाय नेत्रत्रयाय औषटे ओम शम्भुतेजोज्ज्वलज्वालामालिनिपावके ह्रः भ्रामरे ओम ह्रीं हृदयाय नमः ओम चुं शिरसे स्वाहा ओम डिंशिकाय विषटे ओम काम कवचाय हुम ओम ईं नेत्रत्रयाय औषटे ओम ह्रीं चामुण्डाय अस्त्राय भटे ओम खड्गिने शूलिने घोरागदिने चक्रिणे तथा खड्गिने चापिने बाणभुषुण्डे भरिकायुधा हृदयाय नमः ओम शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके पाहि तापज्जा कन्याभिः करवालखेटविलसद्धस्ताभिरासेविता हस्तैश्चक्रधराशिखिरविशिखां चापं गुणन्तर्जने बिभ्राणामनलात्मिकां शक्तिरां दुर्गां त्रिनेत्रां भजे
अनेन सप्तशती प्रथम मध्यम उत्तम चरित्र पारायणेन श्री चंडिका परमेश्वरी प्रेयता। अथ वेदोक्तदेवी सूक्तम् अथ वेदोक्तदेवी सूक्तम् अहं रुद्रेभिरित्यष्टर्चस्य सूक्तस्य वागाम्भृणीर्षिः श्री आदिशक्तिर्देवता त्रिशुच्छन्दः विधीया जगति श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठान्ते जटे विनियोगः। अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो वापिभर्म्यहमिन्द्राग्नि अहमश्विनो भा अहं सोममाहनसं बिभर्म्यहन्त्वष्टारमुतभूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्रे सङ्गमनी वसूनाञ्चिकितुषे प्रथमा यज्ञियानां तामादेवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्ति मयासो अन्नमत्तियो विपश्यति यः प्राणिदिय शृणोत्युक्तम् अमन्तवो मान्त उपक्षियन्ति श्रुधिः श्रुतश्रद्धिमन्ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेदन्तमुग्रं कृणोमि तं ब्रह्माणन्तमृषिन्तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे शरवे हन्तवाऊ अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वोतामूल्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो धिवा पर एना पृथिव्यै तावती महिना सम्बभूव। ॐ शान्ति शान्ति शान्तिः। ಮಹಿಳಾಸು ಮೈಕ್ ಇಲ್ಲದೆ ರಹಸ್ಯತ್ರಯಂ ಹೇಳ್ಕೊಳ್ಳಿ, ಮೈಕ್ ಇಲ್ಲದೆ ಮೆತ್ತಿಗೆ ಹೇಳ್ಕೊಳ್ಳಿ, ಈಗ ರುದ್ರಪಾರಾಯಣ ಆಗುತ್ತೆ. ಓಂ ಓಂ ಶುದ್ಧಸ್ಫಟಿಕಸಂಕಾಶಂ ಶುದ್ಧವಿದ್ಯಾಪ್ರದಾಯಕಂ ಶುದ್ಧಂ ಪೂರ್ಣಂ ಸದಾನಂದಂ ಸದಾ ಶಿವಮಹಂ ಭಜೆ. ಓಂ ನಮೋ ಭಗವತೆ ರುದ್ರಾಯ. ಓಂ ನಮಸ್ತೆ ರುದ್ರಮನ್ಯವಭೂತೋ ತೈಷವೇ ನಮಃ. ನಮಸ್ತೆ ಅಸ್ತು ಧನ್ವನೆ ಬಾಹುಭ್ಯಾಮುದತೆ ನಮಃ. ಯಾ ತೇಷು ಶಿವತಮಾ ಶಿವಂ ಬಭೂವತೆ ಧನುಃ ಶಿವಾಶರವ್ಯಾ ಯಾತವದಯಾನೋ ರುದ್ರಮೃಡಯ. ಯಾ ತೇ ರುದ್ರಶಿವಾ ತನೂರಘೋರಾ ಪಾಪಕಾಶಿನಿ ದಯಾನಸ್ತನು ಭಾಸಂ ತಮ
या गिरिशं ताभिजाकसेः यामि शृङ्गिरिशं तखस्तेऽपि वर्षस्तवे शिवाङ्गिरित्रदाङ्गुरुमाहिकं से पुरुषन्तगत शिवे नमसदा त्वा गिरिशा चावदामसे यदा न सर्वविद्यगत यक्ष्मकं सुमना असत् अध्यवोजदति भक्ता प्रथमो देव्योऽभिषक अङ्गीकश्च सर्वाहान् चम्पयन् सर्वाः स यातु धान्यः असौ यस्ताम्रो अर्णौत बभ्रुस्व मङ्गलः ये चैमाकं रुद्रा हवितो दिक्षु सदा सहस्रशो वै साकं हेरयमहे असव्योपसर्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदसन्नदहार्यः उतैनं विश्वा भूतानि स दृष्टो प्रलयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीनुषेः अतो ये अस्य सत्त्वा नो हन्तेभ्यो करन्नमः प्रमुञ्चदन्मनस्तमुभयो रात्रियोर्ज्यां यासते हस्तै समपरातापगवोप अवतत्यतनस्त्वकं सहस्राक्षसे सुते निशीर्षल्यानामुखाशिमो न सुमना भव विद्यं तनुकपर्दिनो विशल्यो मानवाकं मुत अनेसन्नस्य स महापुरस्सरिसङ्गतिः याते हेतर्मेढुस्तमहस्ते भवुमथे तनुः तयास्मान् विश्वतस्तमयक्ष्मया परिम्बुजा नमस्ते अस्त्वायुधाय नातताय दृष्टवेः उपाभ्यामुदते नमो बाहुभ्यान्तपतन्मने परिते धन्मनो हेतिरस्मान् पुनक्तु विश्वतः अतो यशुदस्तपारे अस्मन्निते हितां नमस्ते स्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्येति शान्तपतिहे नमो नमो वृक्षेभ्यो हरिकेशेभ्यो नामतहे नमो नमः सस्मिन्दराय तुषेमदेवते नामतहे नमो नमो बब्लुसाय विव्याधिनेन्ना नामतहे नमो नमो हरिकेशायोमवेदिने पुष्टा नामतहे नमो नमो शेहेते जगदाम्पतिहे नमो नमो रुद्राय तदाविने क्षेत्राणामतहे नमो नमः सोतायाहं ध्यायोनामतहे नमो नमो रोहिताय स्तपतये वृक्षाणामतये नमो नमो मन्त्रिणे वाणिजाय कक्षानामतहे नमो नमो भूतये वाणिवस्कृताय औषधे नामतहे नमो नमो उच्चैर्घोषाय क्रन्दयते मध्ये नामतहे नमो नमः कृत्स्नवेदाय धावते सर्वनामतहे नमः नमः सहमानाय व्याधिनः व्याधिने नामतहे नमो नमः ककुमाय संज्ञिनेः सेनानामतये नमो नमो शङ्किन इषुधिमते तत्करान् पतये नमो नमो वञ्जते परिवञ्जते स्थायो नामतहे नमो नमो निचेरवे परिचरायारण्या नामतहे नमो नमः श्रकाभ्यो जगागं सद्भ्यो पुष्णतामतहे नमो नमो भ्यो रक्तञ्जलभ्य प्रकृन्तानां पतये नमो नमः उष्णेशुने गिरिचर कुलञ्चानां पतये नमो नमः ईशमध्यो धन्भाव्यभ्यश्च वो नमो नमः धन्वानेभ्यः प्रतिधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो वेद्यन्तेभ्यश्च वो नमो नमः मुकटाभ्यश्च वो नमो नमो इच्छेभ्यो कृत्तपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यस्तेभ्यो निषादेभ्यश्च वो नमो नमः इषकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कवर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिवविष्टाय च नमो वेणुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च समृद्धने च नमो अक्रियाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शेभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वेभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रदेश्रवाय च नमः आशुषेणाय च अशुरताय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे च प्रमृताय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च श्रुतिमते च नमस्ते श्रेयसवे च आयुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च मध्याय च नमः काट्याय च नीप्याय च नमः सोत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च
च नमः कोऽप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रदरणाय चोत्तरणाय च नमः आचार्याय च लाद्याय च नमः षष्ट्याय च भेण्याय च नमः शिखद्याय च प्रवाह्याय च नमैरण्याय च प्रपथ्याय च नमः किगंशिराय च क्षयणाय च नमः कवर्दिने च पुलस्तये च नमो गोष्ट्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च कक्वरेष्ठाय च नमो हरयाय च निवेष्ट्याय च नमः पागं सव्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्ण्याय च वर्णसद्याय च नमो पगरमाणाय च भिघ्नते च नमः आखिरते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागमृतयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्मत्केभ्यो नमः निर्हतेभ्यो नमः रेवत्केभ्यः द्रापे अन्धसुष्पदे दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां पशूनां माभेर्मा रोमो येषां किञ्चनाममत या ते शिवा धनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजेतया नो नृणजीवसे हिमागं रुद्राय तमसे कवर्दिने शयन्वीराय प्रभरामहे मतिं यथा न समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रो धनो वयस्पति क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुराय जय पितादश्चामपरुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकं मानवुक्षन्तमुदमानवुक्षितं मानो मधीपितरं मोतमातरं प्रियामानस्तनवो रुद्ररीर्षः मानस्तोकेतनये मानः आयुषमानो गोषुमानो अश्वेषुरीर्षः वीरान् मानो रुद्रभामिमधीरस्मन्तो नमसा विधेमते आरात्ते गोर्णमुद क्षयद्वीराय स्वर्णमस्मेते अस्तो रक्षासनो अधिसदेव प्रोह्यता च नः शर्म यच्छद्विबर्हाः सुहे श्रुतं कर्तसदयुवानं मृगन्न भीममुपहत्तमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तुसेनाः परिणो रुद्रस्य हेतर्वणक्तपरित्वेषस्य दुर्मतिलक्षायोः अवस्थिरामगवर्भ्यस्तनुष्वमेधसोगायतनयाय मृणया मेढुस्तमशिवतमशिवो न स्वमनाभव परमे वृक्षायुधन्निधाय कृत्तिम्बसान आचर पिनाकं विप्रदागहि विकीर्तविलोकित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोन्नमस्मन्निव पन्तुताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामेशानो भगवः पराचीनामुखाकृते सहस्राणि सहस्रशो ये रुद्राधिभूम्याः ते साकं सहस्रयोजने धन्वानि धन्मसे अस्मिन् महत्यर्णवेन्दरिक्षे भवादि नीलग्रीवास्य निकण्ठा शर्वादक्षमाचरा नीलग्रीवास्य निकण्ठादिवकं रुद्रा उपश्रुताः ये वृक्षेषु सस्मिन्दरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्तवर्धिनः ये अन्नेषु विबिभ्यन्ति पात्रेषु विपतो जनान् ये पतां पचिरक्षय ऐलभृताय व्युदः ये तीर्थानि प्रचरन्ति सखावन्तो निषङ्गिणः य एतावन्तस्थवो यागं सत्सदिशो रुद्रावितस्थिरे ते सागं सहस्रयोजने वधन्वानि धन्मसि नमो रुद्रेभ्यो ये पृथिव्याय अन्तरिक्षे ये दिव्योषामन्नं वातो वरिशमिषवस्तेभ्यो दश प्राचे दश दक्षिणा दश प्रदेशेतसोऽधिचेतसोऽन्वास्तेभ्यो नमस्ते नो मृण्यन्तु ते यं विस्मयस्तनो द्वे स्थितौ वोजं वेददामि त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकविवन्दनान् मृत्योर्मुक्षेयमामृतात् यो रुद्रो अग्नौ यो अप्सुयो
ओषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु ये ते सहस्रमयुधं पाशा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेन मान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे भाहि तपष्टकीयस्व सुतन्वायो विश्वस्य क्षयति मे सदस्य यक्ष्वा महेशो मनसाय रुद्रन्नमो भिर्देवमसुरन्दुमस्य अयं मे हस्तो भगवान् अयं मे भगवत्तर अयं मे विश्वभेयेश जोयगं शिवा विमर्शनः ॐ शान्ति शान्ति शान्तिः शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे त्रिविनन्द मे यन्ता च मे धर्ता च मे क्षेमश्च मे ततश्च मे विश्वञ्च मे महश्च मे संविच्च मे न्यात्रञ्च मे सोश्च मे प्रसोश्च मे क्षीरं च लयश्च मरुतं च मे हृदं च मे यक्ष्मं च मे रामयश्च मे धीमातुश्च मे दीर्घायुत्वं च मे रवित्रं च मे भयं च मे सुगं च मे सयनं च मे सोषा च मे सुदिनं च मे ॐ शान्ति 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 हर हर नमः पार्वती पतये हर हर महादेव उत्कीर्ण मंत्र जपं करिष्ये 21 वारम् ओम श्रीं क्लीं ह्रीं सप्तशतीचण्डिके उत्कीर्णं गुरुकुरु स्वाहा इतः पूर्वम् इतः पूर्वं प्राणबुद्धि देह धर्माधिकारतः जाग्रत स्वप्न सुषुप्ति अवस्थासो मनसा वाचा कर्मणा यत्स्मृतं यदुक्तं तत्सर्वं ब्रह्मार्पणं भवतु स्वाहा ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते स्वाहा सप्त सप्त योनिना प्रणस्व सप्तते अग्नेदमिद सप्तजिह्वा सप्तर्षे सप्तदेवं कीराणि ओम अथ उत्कीर्णमन्त्रजपं करिष्ये ओम श्रीं ह्रीं क्लीं सप्तशतीचण्डिके उत्कीर्णं गुरुकुरु स्वाहा ओम श्रीं क्लीं ह्रीं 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 सप्तशतीचण्डिके उत्कीर्णं
उत्कीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तशतिचण्डिके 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 उत्कीर्णं कुरु स्वाहा